ॐ श्री गुरवे नमः। श्री सर्वारिष्टशान्तिस्तोत्रम्। ॐ नश्यन्तु प्रेतकूष्माण्डा, नश्यन्तु दोषकानराः, साधकानां शिवाः सन्तो आम्नाय परिपालकाः। जयन्ति मातरः सर्वा, जयन्ति योगिनी गणाः, जयन्ति सिद्धडाकिन्यो, जयन्ति गुरुपङ्क्तयः, जयन्ति साधवः सर्वे, विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना, जयन्ति पूजका नराः। यजन्तु अणिमाः सिद्धा, नन्दन्तु कुलदेवताः, ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः। चन्द्रसूर्यादयो देवास्तुष्यन्तु मम भक्तितः। नक्षत्राणि ग्रहा योगाः, करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पा नद्यश्च पक्षिणः। पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा। ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा। शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः। वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः, ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः। दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः, ते ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया। साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः, डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये। द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया। ॐ नश्यन्तु प्रेतकूष्माण्डा, नश्यन्तु दोषकानराः, साधकानां शिवाः सन्तो आम्नाय परिपालकाः। जयन्ति मातरः सर्वा, जयन्ति योगिनी गणाः, जयन्ति सिद्धडाकिन्यो, जयन्ति गुरुपङ्क्तयः, जयन्ति साधवः सर्वे, विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना, जयन्ति पूजका नराः। यजन्तु अणिमाः सिद्धा, नन्दन्तु कुलदेवताः, ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः। चन्द्रसूर्यादयो देवास्तुष्यन्तु मम भक्तितः। नक्षत्राणि ग्रहा योगाः, करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पा नद्यश्च पक्षिणः। पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा। ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा। शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः। वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः, ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः। दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः, ते ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया। साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः, डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये। द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया। ॐ नश्यन्तु प्रेतकूष्माण्डा, नश्यन्तु दोषका नराः, साधकानां शिवाः सन्तो आम्नाय परिपालकाः। जयन्ति मातरः सर्वा, जयन्ति योगिनी गणाः, जयन्ति सिद्धडाकिन्यो, जयन्ति गुरुपङ्क्तयः, जयन्ति साधवः सर्वे, विशुद्धाः कौलिकाश्च ये
समयाचारसम्पन्ना जयन्ति पूजका नराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास्तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहा योगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनश्च हृदया भ्रष्टाश्च ये साधकाः ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषका नराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजका नराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास्तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहा योगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनश्च हृदया भ्रष्टाश्च ये साधकाः ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषका नराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजका नराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास्तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहा योगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव
पर्वताः कन्दरागुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजकानराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास्तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहायोगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरागुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजकानराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास्तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहायोगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरागुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते ते यान्तु विनाशमत्र समये
श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया। ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः। जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजका नराः। यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः। चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहा योगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा। ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः। वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः। दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया। ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः। जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजका नराः। यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः। चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहा योगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा। ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः। वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः। दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया। ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः। जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः
जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजका नराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः इन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहा योगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनश्च हृदया भ्रष्टाश्च ये साधकाः ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः एते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषका नराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजका नराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः इन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहा योगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनश्च हृदया भ्रष्टाश्च ये साधकाः ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषका नराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजका नराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः इन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहा योगाः
कर्णाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजकानराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहायोगाः कर्णाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजकानराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहायोगाः कर्णाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः ये पापधिया विदूषणकरा
मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषका नराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजका नराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास्तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहायोगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरागुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषका नराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजका नराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास्तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहायोगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरागुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनष्टहृदया भ्रष्टाश्च ये साधकाः ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा
नश्यन्तु दोषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजकानराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहा योगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पा नद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनश्च हृदया भ्रष्टाश्च ये साधकाः ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजकानराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहा योगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पा नद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरा गुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनश्च हृदया भ्रष्टाश्च ये साधकाः ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजकानराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः
ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहायोगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरागुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनश्च हृदया भ्रष्टाश्च ये साधकाः ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजकानराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहायोगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरागुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनश्च हृदया भ्रष्टाश्च ये साधकाः ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया ॐ नश्यन्तु प्रेतकूष्माण्डा नश्यन्तु दूषकानराः साधकानां शिवाः सन्तो आम्नाय परिपालकाः जयन्ति मातरः सर्वा जयन्ति योगिनी गणाः जयन्ति सिद्धडाकिन्यो जयन्ति गुरुपङ्क्तयः जयन्ति साधवः सर्वे विशुद्धाः कौलिकाश्च ये समयाचारसम्पन्ना जयन्ति पूजकानराः यजन्तु अणिमाः सिद्धा नन्दन्तु कुलदेवताः ऐन्द्राद्याः देवताः सपान्तो तृप्यन्तु वास्तुदेवताः चन्द्रसूर्यादयो देवास् तुष्यन्तु मम भक्तितः नक्षत्राणि ग्रहायोगाः करणाराशयश्च ये सर्वे ते सुखिनो यान्तो सर्पानद्यश्च पक्षिणः पशवस्तुरगाश्चैव पर्वताः कन्दरागुहा ऋषयो ब्राह्मणाः सर्वे शान्तिं कुर्वन्तु मे सदा शुभनिवेदिताः सन्तो
मित्रास्तिष्ठन्तु पूजकाः वेदाचारविमर्दनश्च हृदया भ्रष्टाश्च ये साधकाः ये ये पापधिया विदूषणकरा मन्निन्दकाः पूजकाः दृष्ट्वा चक्रमपूर्वमन्दहृदया ये कौलिका दूषकाः ते ते यान्तु विनाशमत्र समये श्रीभैरवस्याज्ञया साधकानां च ये हिंस्त्रा सदेवाम्नाय दूषकाः डाकिनीनां मुखे यान्तो मम निन्दाकराश्च ये द्वेष्टारः साधकानां च ते नश्यन्तु शिवाज्ञया श्रीयामलोक्तं सर्वारिष्टशान्तिस्तोत्रम् श्री सर्वेभ्यो देवी देवताभ्योऽर्पणमस्तु। ॐ श्री सर्वदेवी देवताभ्यो नमः।